గణేశాయ నమ శ్రీ సరస్వత్యై నమ శ్రీ గురుభ్యో నమ దుర్గా సప్తశతి మొదటి అధ్యాయం మనం సులభంగా పారాయణం చేసుకుందాం శ్రీ నమః అథ శ్రీ దుర్గా అథ ప్రథమోధ్యాయ ప్రథమచరిత్రం వినియోగ प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकालीदेवता गायत्रीच्छन्दः नन्दाशक्तिः रक्तदन्तिकाबीजम् अग्निस्तत्त्वं ऋग्वेदस्वरूपं श्रीमहाकालीप्रीत्यर्थे प्रथमचरित्रजपे विनियोगः ध्यानम् ॐ खड्गं चक्रगदेषु चापरिखान् शूलम्भुशुण्डीं शिरः शङ्खं सन्धदतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलाश्मद्युतिमास्यपाददशकां सेवे महाकालिकां यामस्तौत्स्यपिते हरौ कमलजो हन्तुं मधुं कैटभम् ॐ नमश्चण्डिकायै ॐ ऐ मार्कण्डेय उवाच सावर्णिस्सूर्यतनयो यो मनुः कथ्यतेष्टमः निशामय तदुत्पत्तिं विस्तराद्गदतो मम महामायानुभावेन यथा सब सबभूव महाभागः रवेः स्वारोच्छिष्येऽन्तरे पूर्वं चैत्रवंशसमुद्भवः सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य तस्य पालयतः सम्यक् प्रजाःपुत्रानि वौ रसान् बभूवुष्यत्र वो भूपाः कोलाविध्वंसिनस्तदा तस्य तैरभवद्युद्धम् अतिप्रबलदण्डिनः न्यूनैरपि तैर्युद्धे कोलाविध्वंसिभिर्जितः ततः स्वपूरमायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागः तैस्तदाप्रबलारिभिः अरोचिषेऽन्तरे पूर्वं चैत्रवंशसमुद्भवः सुरथो नाम राजा राजाभूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजाः पुत्रानि वौ रसान् बभूवुशत्रवो भूपाः कोलाविध्वंसिनस्तदा तस्य तैरभवद्युद्धम् अतिप्रबलदण्डिनः न्यूनैरपि स तैर्युद्धे कोलाविध्वंसिभिर्जितः ततः स्वपुरमायातो निजदेशाधिपो भवत् आक्रान्तस्समहाभागः तैस्तदा प्रबलारिभिः अमाचैर्बलिविर्दुष्टैः दुर्बलस्य दुरात्मभिः कोशोबलं चापहृतं तत्रापि स्वपुरे ततः ततो मृगया व्याजेन हृतस्वाम्यः स भूपतिः अकीहयमारुह्य जगामगहनं सदत्राश्रममद्राक्षीत् द्विजवर्यस्य मेधसः प्रशान्तश्वापदाकीर्णं मुनिशोपशोभितं तस्थौ कञ्चित् सकालं च मुनिनाथेन सत्कृतः इतिश्चेतश्च विचरं तस्मिन् मुनिवराश्रमे सोऽचिन्तयत्तदा तत्र मम त्वाकृष्टमानसः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृत्यैस्तैरसद्वृत्तैः धर्मतः पाल्यते न वा न जाने मे शूरो हस्ति सदा मदः मम वैरिवशं यातः कान् भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं तेत्या कुर्वन्त्यन्यमहीभृताम् असम्यग्वयशीलस्तैः कुर्वद्भिः सततं व्ययं सञ्चितः सोऽतिदुःखेन क्षयं कोशो गमिष्यति एतच्छान्यच्छसततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे यमेकं ददर्शसः सपृष्टस्तेन कस्त्वं भो हेतुश्चागमनेत्रकः सशोक इव कस्मात्त्वं दुर्मना इव लक्षसे इत्याकर्ण्यवचस्तस्य भूपतेः प्रणयोदितं प्रत्युवाच सतं वैश्यः प्रस्रयावनतो नृपं वैश्य उवाच समाधिर्नामवैश्योऽहम् उत्पन्नो धनिनां कुले पुत्रदारैर्निरस्तश्च धनलोभातसाधुभिः विहीनश्च धनैर्दारैः पुत्रैरादाय मे धनं वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलाकुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः किं नु तेषां गृहे क्षेमम् अक्षेमं किं नु साम्प्रतं कथं ते किं नु सद्वृत्ता दुर्वृत्तः किं नु मे सुताः राजोवाच यैनिरस्तो भवां लुब्धैः पुत्रदारादिभिर्धनैः तेषु किं भवत स्नेहम् अनुबध्नाति मानसं वैश्य उवाच एवमेतद्यथा प्राह भवान् मस्मद्गतं वचः किं करो न बध्नाति मम निष्ठुरता मनः यैः सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः हा। पतिस्वजनहार्दं च हार्दि तेष्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेमप्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्य जायते करोमि किं यन्न मनः तेष्वप्रीतिषु निष्ठुरं मार्कण्डेय उवाच ततस्तौ सहितौ विप्रा तं मुनिं समुपस्थितौ समाधिर्नाम स च पार्थिवसत्तमः कृत्वा तु तौ यथा न्यायम् यथार्हं तेन संविदम् उपविष्टौ कथाः काश्चित् चक्रतुर्वैश्च पार्थिवौ कृत्वा तु तौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टौ कथाः काश्चिच्चक्रतुर्वैश्च पार्थिवौ राजोवाच भगवंस्त्वामहं प्रष्टुम् इच्छाम्येकं वदस्व तत् भगवंस्ता भगवंस्त्वामहं प्रष्टुमिच्छाम्येकं वदस्व तत् दुःखाय यन्मे मनसः स्वचित्तायत्ततां विना दुःखाय यन्मे मनसः स्वचित्तायत्ततां विना मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमे तन्मुनिसत्तमा मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमे तन्मुनिसत्तमा अयञ्च निकृतः पुत्रैः दारैर्भृत्यैस्तथोज्झितः स्वजनेन च सन्त्यक्तः हा, तेषु हार्दी ता अयञ्च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोज्झितः स्वजनेन च सन्त्यक्तस्तेषु हार्दी तथाप्यति एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ तत् एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ तत्किमे तन्महाभागा यन्मोहोज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता ऋषिरुवाचा ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयाश्च महाभागा याति चैवं पृथक् पृथक् दि दिवान्धाः प्राणिनः केचित् रात्रावन्धास्तथा परे केचिद्दिवा तथा रात्रौ पाणिनस्तुल्यदृष्टयः ज्ञानिनो ज्ञानञ्च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणाञ्च यत्तेषां तुल्यमन्यत्तथोभयोः ज्ञानेऽपि सति पश्यैतान् पतङ्गाच्छावचिञ्चुषु कणमोक्षादृतान्मोहात् पीड्यमानानपिक्षुधा मनुष्य मनुजव्याघ्र साषा प्रति लोभा प्रत्युपकारा नन्वेतान किं न पश्यसी ममता वर्ते मोहगर्ते निपाति महामाया प्रभावेना संसारस्थिति तन्म तन्नात्र विस्मयकार्यो योगनिद्रा जगत्पतेः महामाया हरेश्चैषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य महामाया प्रयच्छति तया विसृज्यते विश्वं जगदेतच्छराचरं सैषा प्रसन्ना वरदा नृणां भवति मुक्तये साविद्या परमा मुक्तेः हेतुभूता हे सनातनी संसारबन्धहेतुश्च सर्वेश्वरेश्वरी राजोवाच भगवन् का हि सा देवी ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं द्विजा यत्प्रभावा च सा देवी यदुद्भवा तत्सर्वं श्रोतुमिच्छामि तत्तो ब्रह्मविदां वरा नित्यैव सा जगन्मूर्तिः तया सर्वमिदं ततं तथापि तत्समुत्पत्तिः बहुधा श्रूयतां मम देवासीद्यर्थम आविर्भवती यदा उत्पन्ने तदा लोके साधीये योग निद्रा यदा विष्णु जगते आस्थयशेषमजत कल्पे भगवान्भु तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटभौ विष्णुकर्णमलोद्भूतौ हन्तुं ब्रह्मा नमुद्यतौ सनाभिकमले विष्णोः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तं च जनार्दनम् तुष्टावयोगनिद्रां ताम् एकाग्रहृदयस्थितः विबोधनार्थाय हरेः हरिर्नेत्रकृतालयम् विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोः अतुलां तेजसः प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं स्वधात्वं हि वषत्कारस्वरात्मिका सुधात्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यन्नुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवि जननी परा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा विसृ सृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोस्य जगन्मये मया महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महेश्वरी प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिः मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमेश्वरी त्वं हैः त्वं बुद्धिर्बोधलक्षणा लज्जापुष्टिस्तथा तुष्टिः त्वं शान्तिक्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिनी तथा शङ्खिनी चापिनी बाणभुषुण्डी परिघायुधा सौम्या सौम्यतराशेष सुन्दरी परापराणां परम त्वमेव परमेश्वरी इच्छ किञ्चित् क्वचिद्वस्तु सदसत्त्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे मया यया त्वया जगत्स्रष्टा यो जगत् सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वरः विष्णुशरीरग्रहणम् अहमीशान एव च कारिदाश्रेतोतस्त्वां कस्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैस्वैः उदारैर्देवि संस्तुता मोहयैतौ दुरादर्शौ असुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्चक्रियतामस्य हन्तुमेतौ महासुरौ ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र भेधसा विष्णोः प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रास्य नासि बाहुहृदयेभ्यस्ततो रसः निर्गम्यदर्शनेतस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथः तया मुक्तो जनार्दनः उत्तस्थौ च जगन्नाथः तया मुक्तो जनार्दनः एकार्णवे हि शयनाः ततः सदृशे च तौ मधुकैतभौ दुरात्मानौ अतिवीर्यपराक्रमौ क्रो क्रोधरक्ते क्षणा ब्रह्माणं समुत्थाय ततस्ताभ्यां युधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तावप्यतिबलोन्मत्तौ महामायाविमोहितौ उक्तवन्तौ वरोन्मत्तो व्रियतामिति केशवं श्रीभगवानुवाच भवेत् भवेतामद्य मे तुष्टौ मम बध्यावभावपि उवाच तदा सर्वोमी जगत विलोक्यता गि भगवान् क्षण आवाज ही नौर्वी सलिलेन परप्लुता ऋषिर्वाचा तथेत्युक्त्वा भगवता शंखचक्रगदा भृता कृवा चक्रे जघनेशिरसीतयोः एवमेषा समुत्पन्ना ब्रह्मा ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयशृणु वदामि ते ॐ ऐं ॐ श्रीमाकंडेयपुराणे सवर्णिके देवी दी महात्म्ये मधुकटभवधो नाम प्रथम